चतुर्भुजो जगन्नाथः कण्ठशोभितकौस्तुभः पद्मनाभो देवगर्भश्चन्द्रसूर्यविलोकनः जगन्नाथो लोकनाथो नीलाद्रीशः परो हरिः दीनबन्धुर्दया सिन्धुः कृपालुः जनरक्षकः क्षोभ्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्रो वासुदेवो माधवो मधुसूदनः दैत्यरिः पुण्डरीकाक्षो वनमाली बलप्रियः ब्रह्मा विष्णु वृष्णिवंशो मुरारिः कृष्णकेशवः जीवपालश्च शूरः संसारपालकः एकोनेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहुः शतबाहुः सहस्रकाः पद्मपत्र विशालाक्षः पद्मगर्भ परो हरिः सर्वदेवा प्रियंकरः विश्वव्यापी दारुरूपश्चन्द्रसूर्यविलोचनः गुप्तगन्धोपलब्धिश्च तुलसी प्रीतिवर्धनः जगदीशः श्रीनिवासः श्रीपतिः श्रीगदाग्रजः पद्मपाणि रमूर्तिर्जगदाश्रयः पद्मनाभो निराकारः निर्लिप्तः पुरुषोत्तमः कृपाकारः जगद्व्यापी श्रीकरः शङ्खशोभितः समुद्रकोटिगम्भीरो देवता प्रीतिदः सदा धनदाता च
विश्वमूर्तिर्महाबुद्धिः पराक्रमः सर्वबीजार्थचारी च द्रष्टवेदपतिः सदा सर्वजीवस्य जीवश्च गोपतिर्मरुतां पतिः मनोबुद्धिरहङ्कार कामदेक्रोधनाशनः कामदेवः कामपालः कामङ्गः कामवल्लभः शत्रुनाशी कृपासिन्धुर्कृपालुः परमेश्वरः देवत्राता देवमाता भ्राता बन्धुः पिता सखा बाणवृद्धस्तनूरूपो विश्वकर्मा बडो बडः अनेकमूर्तिः सततं सत्यवादी सतङ्गतिः लोकब्रह्म बृहद्ब्रह्म स्थूलब्रह्म सुरेश्वरः जगद्व्यापी सदाचारी सर्वभूतश्च भूपतिः दुर्गपालः क्षेत्रनाथो रतिशो रतिनायकः बळी विश्व बळाचारी बळदो बळी वामनः दरः सहस्रचन्द्रः परमः परपालकः अकारादिमकारान्तो मध्योकारः स्वरूपधृक् स्तुतिस्थायी स्वमपाश्च स्वाहाकारः स्वधाकारः मत्स्यः कूर्मो वराहश्च नरसिंहश्च वामनः परशुरामो महावीर्यो रामो दशरथात्मजः देवकीनन्दनः श्रेष्ठो नृहरिः नरपालकः वनमाली देहधारी पद्ममाली विभूषणः मल्लिकामाळधारी च जातिज्योति प्रियः सदा बृहत्पिता महापिता ब्राह्मणो ब्राह्मणप्रियः कल्पराजः खगपतिर्देवेशो देववल्लभः परमात्मा बडो राज्ञं माङ्गल्यं सर्वमङ्गलः सर्वबलो देहधारी राज्ञं च बलदायकः नानापक्षी पतङ्गानां पावनो परिपालकः वृन्दावनविहारी च नित्यस्थलविहारकः क्षेत्रपालो मानवश्च भुवनो भवपालकः तत्त्वं रजस्तमो बुद्धिरहङ्कार परोपिता आकाशङ्गः रविः सोमो धरित्री धरणीधरः निश्चिन्तो योगनिद्रश्च कृपालुः देहधारकः सहस्रशीर्षा श्रीविष्णुर्नित्यो जिष्णुर्निरलयः कर्ता च धाता च सत्यदिख्यादिपालकः कमलाक्षः स्वयंभूतः कृष्णवर्णो वनप्रियः कल्पद्रुमः पादपादिः कल्पकारी स्वयं हरिः देवानां च गुरुः सर्वदेवरूपो नमस्कृत्यः निगमागमचारी च कृष्णगम्या स्वयं जसाः नारायणो नराणां च लोकानां प्रभुरुत्तमः जीवानां परमात्मा च जगद्वन्द्यः परोजमाः भूतवासी परोक्षश्च सर्ववासी चराश्रयः कन्दर्परक्षकारी च कामदेव पितामहः कोटिभास्कर संज्योतिः कोटिचन्द्र सुशीतलः कोटिकन्दर्पलावण्यः काममूर्तिर्बृहत्तपः मथुरापुरवासी च द्वारिको द्वारिकापतिः मथुरापुरवासी च
द्वारिको द्वारिकापतिः वसन्ताऋतुनाथश्च माधवः प्रीतिदः सदा श्यामबन्धुर्घनश्याम घना समद्युतिः अनन्तकल्पवासी च कल्पसाक्षी च कल्पकृत् चतुर्मूर्तिर्चतुर्बाहुश्चतुर्युगपतिर्भवः रामकृष्णो युगान्तश्च बलभद्रो बलबली लक्ष्मीनारायणो देवः शाळग्रामशिणप्रभुः प्राणपानः समानश्च दानव्यानौ तथैव च प्राणुपानः समानश्चोदानव्यानौ तथैव च पञ्चात्मा पञ्चतत्त्वं च शरणागतपालकः यत्किञ्चित् दृश्यते लोके तत्सर्वं जगदीश्वरः जगदीशो महद्ब्रह्म जगन्नाथाय ते नमः। चल वाले तू न संभाले तो हमें कौन संभाले। तू न संभाले तो हमें कौन संभाले। जगन्नाथ चकानैन जगन्नाथ चकानैन नीलाचल वाले तू न संभाले तो हमें कौन संभाले। तू न संभाले तो हमें कौन संभाले। जगन्नाथ चकानैन नीलाचल वाले तू न संभाले तो हमें कौन संभाले। तू न संभाले तो हमें कौन संभाले। मेरी ये नैया है अब तो तेरे हवाले। मेरी नैया है अब तो तेरे हवाले। अरे मेरी ये नैया है अब तो तेरे हवाले। मेरी नैया है अब तो तेरे हवाले। अरे तू न संभाले तो हमें कौन संभाले। तू न संभाले तो हमें कौन संभाले। जगन्नाथ